हरिः ॐ। यस्मिन् सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो याति परं जयति सोऽच्युतः। स्मृत्वा विष्णुं समुत्थाय कृतशौचो यथाविधि धौतदन्तः समाचम्य स्नानं कुर्याद्विधानतः। उद्धृतेति मृदालिप्य द्विषडष्टषडक्षरैः त्रिन्निमज्जाप्य सूक्तेन प्रोक्षयित्वा पुनस्ततः। मृदालिप्य निमज्य त्रिर्जपेदघमर्षणम् स्रष्टारं सर्वलोकानां स्मृत्वा नारायणं परम्। यतः श्वासो निमग्नोऽप्सु प्रणवेनोत्थितस्ततः सिञ्चयेत् पुरुषसूक्तेन स्वदेहस्थं हरिं स्मरन्। वसित्वा वास आचम्य प्रोक्ष्याचम्य च मन्त्रतः गायत्र्या चाञ्जलिं दत्त्वा ध्यात्वा सूर्यगतं हरिम्। मन्त्रतः परिवृत्याथ समाचम्य सुरादिकान् तर्पयित्वा निपीड्याथ वासो विस्तृत्य चाञ्जसा। अर्कमण्डलगं विष्णुं ध्यात्वैव त्रिपदीं जपेत् सहस्रपरमां देवीं शतमध्यां दशावराम्। आसूर्यदर्शनात् तिष्ठेत् ततस्तूपविशेत्वा पूर्वां सन्ध्यां सनक्षत्राम् उत्तरां सदिवाकराम्। उत्तराम् उपविश्यैव वाग्यतः सर्वदा जपेत्। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुः धृतशङ्खचक्रः। गायत्र्यास्त्रिगुणं विष्णुं ध्यायन्नष्टाक्षरं जपेत्। प्रणम्य देवान् विप्रांश्च गुरूंश्च हरिपार्षदान्। एवं सर्वोत्तमं विष्णुं ध्यायन्नेवार्चयेद्धरिम्। ध्यानप्रवचनाभ्यां च यथा योग्यम् उपासनम्। धर्मेणेज्या साधनानि साधयित्वा विधानतः स्नात्वा सम्पूजयेद्विष्णुं वेदतन्त्रोक्तमार्गतः। वैश्वदेवं बलिं चैव कुर्यान्नित्यं तु तर्पणम्। इष्टं दत्तं हुतं जप्तं पूर्तं यच्चात्मनः प्रियं दारान् सुतान् प्रियान् प्राणान् परस्मै सन्निवेदयेत्। भुक्तशेषं भगवतो भृत्यातिथिपुरःसरः भुञ्जीत हृद्गतं विष्णुं स्मरन् तद्गतमानसः।